जग्राह पाठ्यं ऋग्वेदात् सामभ्योगीतमेव च यजुर्वेदादभिनयान् रसानादर्वनादपि नाट्यान्नृत्यं नृत्यमिति मुनिभिः परिकीर्तितं नाट्यं तन्नाटकं चैव पूज्यं पूर्वकथायुतं भावाभिनयहीनं तु नृत्यमित्यभिधीयते रसभावव्यञ्जनादियुक्तं नृत्यमितीर्यते ये तत्त्रयं द्विधा भिन्नं लास्यताण्डवसंज्ञकं सुकुमारं तु तल्लास्यम् उद्धतं ताण्डवं विदुः तन्वी रूपवती स्यामपि नोन्नतपयोधरा प्रगल्भा सरसा कान्ता कुशलाग्रहमोक्षयोः चानीताललया विघ्ना मण्डलस्थानपण्डिता हस्ताङ्गस्थाननिपुणा करणेषु विलासिनी विशाललोचना गीता वाद्यतालानुवर्तिनी पराध्याभूषा सम्पन्ना प्रसन्नमुखपङ्कजा नातिस्थूला नातिकृशा नात्युच्चा नातिवामना एवं विधा गुणोपेता नर्तकी समुदीरिता पुष्पाक्षी केशहीना च स्थूलोष्टिलम्बितस्तनी अतिस्थूलाप्यतिकृशा अत्युच्चाप्यतिवामना कुब्जा च स्वरहीना च वेश्यनाट्यवर्जिता किङ्किण्यः कांसविरचिताः एकैकाङ्गुलिकान्तरं सुस्वरास्या सुरूपास्या सूक्ष्मा नक्षत्रदेवता बद्नीलसूत्रेण ग्रन्थिभिश्च पुनः शतद्वयं शतं वापि पादयोः नाट्यकारिणी ध्रुवमट्यारूपकस्य जम्पे त्रिपुट एव च अटताला एकतालस्य सप्ततालः प्रकीर्तितः पताकः त्रिपताको अर्धपताकः कत्तरीमुखः मयूराख्योद्धचन्द्रास्याप्यरालः सुखतुण्डकः मुष्टिश्च शिखराख्यस्य कपिद्धः कटकामुखः सूचीचन्द्रकला पद्मकोशः सर्पशिरस्तदा मृगशीर्षः सिंहमुखः काङ्गूलशालपद्मकः चतुरो भ्रमरश्चैव हंसास्यो हंसपक्षकः समदं सोमुकुलश्चैव ताम्रचूडः त्रिशूलकः इत्यसंयुतहस्तानाम् अष्टाविंशतिरीरिता उत्कटितः समं चैव तथाग्रतलसञ्चारः अञ्चितः कुञ्चितः सूचीपादः षोडाः प्रकीर्तितः आङ्गिको वाचिका तद्वाहार्या सात्विको परः चतुर्धाभिनयः तत्र चाङ्गिको गैर्निदर्शितः अञ्जलिश्च कपोतश्च कर्कटः स्वस्तिकस्तदा डोलाहस्तः पुष्पपुटः उच्छङ्गः शिवलिङ्गकः कटकावर्धनश्चैव कर्तरी स्वस्तिकस्तदा शकटः शङ्खचक्रौ च सम्पुटः पाशकीलकौ नश्यः कूर्मो वराहश्च गरुडो नागबन्धकः कट्वभेरुण्डकाख्यश्च अवहितत्तदैव च चतुर्विंशतिसङ्ख्याकाः संयुताः कथिताः कराः सममुद्वाहिताधोमुखा आलोलितं दुतं कम्पितं च परावृत्ता उक्षिप्तं परिवाहितं नवधा कथितं शिष्यं नाट्यशास्त्रविशारदैः सममालोकितं साची प्रलोकितनिमीलिते उल्लोकितानुवृत्ते च तथा चैवावलोकितम् इत्यष्टौ दृष्टिभेदाः स्युः कीर्तिताः पूर्वसूरिभिः सुन्दरी च तिरश्चीना तथैव परिवर्तिता प्रकम्पिता च भावग्नैः ज्ञेया ग्रीवा चतुर्विधा सहजा पतितोक्षिप्ता चतुरारेचिता तदा कुञ्चितेति षडेवात्रा भ्रूचातुर्यवति क्रियाः शृङ्गारहास्य करुणा रौद्रवीरभयानकः भीभत्साद्भुतशान्तस्य नवनाट्ये रसाः स्मृता सम्पत्काले विपत्काले
यानमुञ्चति वल्लभं शीलाजवगुणोपेता सा स्वीया परिकीर्तिता मुग्धा मद्या प्रगल्भेति त्रेधा सा तु निगद्यते परानुरागव्यापारे गोपने दत्तमानसा परकीयेति सा प्रोक्ता भरतागमवेदिभिः सा च कन्या परोढेति द्विविधा परिकीर्तिता सामान्य चैवस्त्या गणिका प्रागल्भ्यदाशयुत् वित्तमात्रा स या लोके पुरुषेष्वनुरागिणी गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः सभाकल्पतरुद्भाति वेदशाखोपशोभितः सहस्रपुष्पसमाकीर्णा विद्वद्भ्रमरशोभितः अष्टविधशृङ्गारः स्वाधीनपतिका चैव तथा वासकसज्जिका विरहत्कण्डिता प्रोक्त विप्रलब्धा च खण्डिता कलहान्तरिता चैव तथा प्रोषितभद्रुका तथा विसारिका चैव मष्टदानायिका मताः स्वाधीनपतिका प्रियोपलालिता नित्यं स्वाधीनपतिका मता वासकसज्जिका प्रियागमनवेलायां मण्डयन्ती मुहुर्मुहुः केलिगृहं तदात्मानां सा स्याद्वासकसज्जिका विरहत्कण्ठिता अनागसि प्रियतमे चिरयत्युकतुया विरहत्कण्ठिता भाववेदभि परिकीर्तिता विप्रलब्धा क्वचित्सङ्केतमावेद्य तत्र नाथेन वञ्चिता स्मरार्था विप्रलब्धेति कथिता भावकोविदैः खण्डिता उल्लङ्घ्य समयं यस्याः प्रेयानन्योपभोगवान् भोगलक्ष्मां कितः प्रातर्रागचेष्टा हि खण्डिता कलहान्तरिता या सभीनां पुरः पादपतितं वल्लभं रुषा निराशा पश्चात्तापति कलहान्तरिता तु सा प्रोषितभद्रुका देशान्तरगते कान्ते खिन्ना प्रोषितभद्रुका अभिसारिका मदनानलसन्तप्ते याभिसारिमतिप्रियं स्वयं वाकीसरेद्यातु सा भवेदभिसारिका।